माकलयितुं परमाततोऽयम् इशोप्य ईश्वरपदं समुपैति तादृ को नः स्तवं किमिव तावकमाददातु समुपैति तादृ क्यो नः स्तवम् किमिव किन्तु गृणतत्सवलोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः नाडम्बरं स्पृशति दण्डधरस्य दण्डः तल्लेश लितभवाम्बुनिधि यदोयं तन्नाम संस्कृतिरियं न पुनः स्तुतिस्ते तन्नाम संस्कृतिरियं पुनः स्तुस्तिस्ते त्वं चिन्तनादरसमुल्लसप्रमेय नन्दोदयाद्रमुदितः स्फुटरोम सदेत्यमुं मातर्नमामि सुदिनानि सदेत्यमुं त्वमभ्यर्तयेतमिति पूरयतः केशव इन्द्रेन्दु मौलिविदि केशवौलिरत्ना रोचिश्च योगलितम्बाद रोचयु चेतो चेतो नत् मम सदा प्रतिबिम्बिता चेतो नत् मम सदा प्रतिबिम्बिता भूयो भवानी तिलोद्धतक्षितीतलस्य वराहमूर्ते वराहमूर्ते वारहमूर्तिर किलार्दकरि त्वमेव रालेय रश्मिसुकलसितावर्तन् स त्वं देवी वामतनुबाकः प्तकन कोज्जलकान्तिमन्तर्ये चिन्तयन्ति त्वाम्ब तप्तकनकोज्जलकान्तिमन्तर्ये चिन्तयन्ति युवतीता क्ता चक्रायुद्धां त्रिनयानां वरपोत्रिवक्ता तेषां पदाम्बुजयुगम् प्रणमन्त्री देवः तेषाम् लितपापचयस्य माता माता मकोऽपि यस्य न सतो गणनामुपैः देवासुरोरगनृपूजितपादपीठः कस्य श्रियः स तलुवाजनादान किं दुष्करं त्वयि मनोविषयम् गतायाम् किं दुष्करं त्वयि मनोविषयम् गता किं दुर्बरं त्वयि सकृत्पतिमागतायां किं दुर्बरं त्वयि सकृत्पतिमागतायां किं दुर्जयं त्वयि कृतस्थितिपादपुंसा किं दुर्जयं त्वयि कृतस्थितिवादपुंसा इति ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು